देवताकार्यसिद्ध्यर्थं सभास्तं समुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्खचक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रूजविषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ति भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहैः पीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंहितम् अन्नृणे जायते सत्यो धनं शीघ्रमवाप्नुयात्। ಈ